सीराज्यं सप्तास्य संपरिदयः देवायज्ञं तं यज्ञं बर्हिषि प्रोक्षन्नो तेन देवाय जनता तस्मात् यज्ञा सद्बहुतः वसुस्तागश्चक्रे वायव्यान्नो तस्मात् यज्ञा सद्बहुतः जग्निरे तस्मात् अजायन्त जग्निरे तस्मात् पुरुषं मुखं किमस्य कौ बाहु ఏమో చూడలేదు మరి ఇప్పుడే కదా వచ్చావు తీసుంటాను ఇప్పుడే కదా अध्यागं वेदाहमेकं पुरुषं महातं सर्वाणि रूपाणि नित्यखिलः माता पुरुषाय मुराजहार तमेवं विद्वान् यज्ञेन यज्ञमयदन्तदेवाः देहनाकं महिमानस्य सन्ते पूर्वे साध्यासन्ति देवाः सम्भूतसुदुरैरसात् समवर्ततादि सत्वस्ताय धनरूपमेते